त्रिपन्तां व्यासस्त्रिपन्ताम् आत्मः बान्धवस्त्रिपन्ताम् ॐ पितृः बान्धवस्त्रिपन्तां मातृः बान्धवस्त्रिपन्तां भूदेवास्त्रिपन्तां भूमनुष्यः त्रिपन्तां देवासुराः तथा नागा यक्ष गन्धर्वकिन्नरः पिशाचः गृहकः सिद्धः कूष्माण्डस्तरवाखगः जलेचरा भूमिचरायः यवादाराश्च जन्तवः ॐ तप्तिमेतैः प्रियांसु मदीतां वनाकिलः नरकेषु समस्तेषु यातनासु च ये स्तः तेषामाप्त्ययमाप्नोति तद्यतिः सलिलं मयः अब्रह्मण्यमतत्वर्तमहं देवर्षिः पित्रे मानवाः तृप्यन्तो पितरं सर्वे मात्रे मात्रा महादया अतितः कुलकोटीनां सप्तदीपानिवासिनाम् अब्रह्मन् ब्रह्मलोका लोका येदस्तु त्रिलोकदम् ये बान्धवांचः ये जन्मनि बान्धवा ये ते सर्वे पितृमायन्तु मद्येताम्बुलाग्रहं यत्र क्वचित् संस्थानां तीर्थेषां पहतात्मनां तेषामाप्नोति द्वितीयं सलिलं मयः मातृवंशमृताये च पितृवंशमृताये गुरुसहस्रो वन्दूनां जाते बान्धवासुधां नरकेस्तु समस्तेतु यातनासु यच स्तः ते सर्वे पितृमायन्तु मध्येताम्बुलाकिलहम् अब्रह्मणो ये मम वंशजातायः मातृ तथा गर्भभवा मदीयः वंशद्वये मम यजमानं सङ्गाताक्तोक्तैवतः जन्मान्तरे सहदोयो मदितां गृहे प्रतितः वासिनश्च सन्दीर्घं तां वेदे प्रणतो गुणोत्तमम् परपितामह मूलिसिंहिः त्रिप्रदाम्यतं सलिलं गङ्गोतकं तस्मै सुधाः मधुमानो वनस्पतिर्मधुमा असुसूर्जाः माद्विर्गावो भवन्तु नः पूर्वसङ्कलति पूर्वोच्चारणगुणगुणसो भारद्वाज गोत्रोत्पन्नः आदित्यस्वरूपयः अस्मतः परपितामहः मूलिसिंहिः त्रिप्रदम्यदं सलिलं गंगोदकं तस्मै सुधाः नमो वः पितरो रसाय नमो वः पितरो सोसाय नमो वः पितरो जीवाय नमो वः पितरो स्वधायै नमो वः पितरो घोराय नमो वः पितरो मन्यते नमो वः पितरो नमो वः गृहान् पितरो दत्तः सतो वः पितरो देवाद्वः पितरो व्यास आदत्तः ओम मधु त्रिवेदम पूर्वसंकलति पूर्वोच्चारणगणसो भारद्वाज गोत्रोत्पन्नाः वसुरताज्मा अस्मत्पितोः ये सिंहि सलिलं गंगोदकं तस्मै सुधा पूर्वसंकलति पूर्वोच्चारणगणसो भारद्वाज गोत्रोत्पन्नाः रुद्रस्वरूपायः अस्मतः पितामहः गमत संजय सलिलं गंगोदकं तस्मै सुधा पूर्वसंकलति पूर्वोच्चारणगणसो भारद्वाज गोत्रोत्पन्नाः आदित्यस्वरूपायः अस्मत् प्रपितामहः मूलिसिंहिः त्रिवेदं सलिलं गंगोदकं तस्मै सुधाः अभिमुञ्जेशानि अस्मिन् ददैः स्वदायः मदन्तो दीहि नमः ओम महापूर्वसंकलति पूर्वोच्चारणगणसो भारद्वाज गोत्रोत्पन्नः वसुरुद्राज्ञाम् अस्मत्पितृव्यः जय संजयः त्रिप्रदाम्यदं सलिलं गंगोदकं तस्मै सुधा त्रिवेदम ऊर्जं वहन्ति रमृतं घृतं पयः लीलालं परिश्रुतं मः स्वदातः तर्पयतः मे पितरं मः ओम महापूर्वसंकलति पूर्वोच्चारणगणसो भारद्वाज गोत्रोत्पन्नः रुद्रस्वरूपः अस्मतः पितामहः गमत सिंह सलिलं गंगोदकं तस्मै सुधाः पितृभ्यः स्वदायिभ्यः स्वदा नमः पितामहेभ्यः स्वदायिभ्यः स्वदा नमः नम प्रपितामहेभ्यः स्वदायिभ्यः स्वदा नमः अक्षन्न पितरः रोमि मदन्त पितरः रोतिः तृप्य पितरः सुधन्वः
हम पूर्व संकलति पुरोच्चार गण गुणो भारद्वाज गोत्रोत्पन्ना रुद्र स्वरूपायाः अस्मतः पितामहः गमत्सिंहिः सलिलं गंगोदकं तस्मै सुधाः होम जे पितराः ये चेनाः याश्च पिताः वग्गुः पूजनाः प्रविधन्मः त्वं वेदयतिः जातवेदः स्वदायुधर्मः सुकृतमः पुरसङ्कलति पुरोच्चारणकरगुणगुणगुणसु भारद्वाज गोत्रोत्पन्नाः रुद्रस्वरूपाय अस्मतः पितामहः गमत्सिंहिः त्रिपिदमिदं सलिलं गंगोदकं तस्मै सुधा त्रिभेदं समीदीयमतिः वसन्तः तावः पितृः वीखे अन्तवे इति समस्तः पितॄणाः वासितिः आगच्छन्तु मे पितरः गृहीत्वीताञ्जलादिनमः खड्गपात्रया खगोति तिल्ल मोटक तुलसी श्वेतचन्दनानि रथेभ्यः दक्षिणाभिमुखो उत्पायः पितृतीर्थेन तुलसीदल श्वेतचन्दनानि प्रदक्षा दक्षिणाभिमुखः भूत्वायः पितृतीर्थेन त्रिकुशायः पितृस्त्रपीतः ओम अच्छा अब भेजिए अंगूठा जो है ना, ये अंगूठे से पड़े दो पानी। अच्छा ठीक ओम महाभूर्वाशः कव्यवाडः नादयोः दिव्यपितरः इह गच्छन्तु य तिष्ठन्तु गृहीत्वीताञ्जलाजनिनः इति प्रतिवात्रपेदः ओम कव्यवाडलनाः त्रिपदं सलिलं गंगोदकं तस्मै सुधा सोमवास्त्रिपः तामिदं सलिलं गंगोदकं तस्मै सुधा अर्जमा पितरं सलिलं गंगोदकं तस्मै सुधा ओम यमस्तर्प्यतं तम सलिलं गंगोदकं तस्मै सुधा अंगिरा स्वाहा पितरास्त्रविलं सलिलं गंगोदकं तेभ्यो सुधा स्वाहा सोमपाः पितरास्त्रिप्रतामिदं सलिलं गंगोदकं तेभ्यो सुधाः ओम हौस्सः मन्तः पितरतामिदं सलिलं गंगोदकं तेभ्यो सुधा स्वाहा उस्मः पितरं त्रिप्रतामिदं सलिलं गंगोदकं तेभ्यो सुधा स्वाहा सुकाल्यः पितरं सलिलं गंगोदकं तेभ्यो सुधा स्वाहा अस्मः पितरं सलिलं गंगोदकं तेभ्यो सुधा स्वाहा अज्जमाः पितरस्ति त्रिप्यमेदं सलिलं गंगोदकं तेभ्यो सुधा अतः यमतर्पणं ओम भूर्वासा चतुर्दशः यमोदयः यमाय गच्छतु य तिष्ठन्तु गृहीत्वा प्रदेदम् ओम यमाय नमः धर्मराय नमः मृतवे नमः अंतकाय नमः वैश्वाय नमः कालाय नमः सर्वभूतराय नमः सर्वोजराय नमः ओम बोधमलाय नमः ओम बोधमलाय नमः ओम धन्याय नमः ओम नीलाय नमः परमेष्ठिने नमः ओम परमेष्ठिने नमः गृहोदराय नमः चित्राय नमः चित्रगुप्ताय नमः एते यः चतुर्दशः यमा स्वस्तिः कुर्वन्तु ते सदा अभिमुखः यवजलेन देवतीर्थेन सभ्येन मृदेदः मरिचदयोदशः भूर्वसः मरीचादयो दश ऋषयः य गच्छन्तु य तिष्ठन्तु ददः प्रदेदः ओम मर्चत्रिवन्ताम् ओम मथिरत्रिवन्ताम् ओम अंगिथिरत्रिवन्ताम् ओम पुलशत्रिवन्ताम् ओम ओम क्रतुस्त्रिवन्ताम् ओम प्रजेशात्रिवन्ताम् ओम वसिष्ठत्रिवन्ताम् ओम मृगस्त्रिवन्ताम् नारदस्त्रिवन्ताम्